श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ षोडशोऽध्यायः। நான்காவது ஸ்கந்தம் 16வது அத்தியாயம். துதி பாடகர்கள் மன்னர் பிருத்துவை துதித்தல். மைத்ரேய உவாச்ச இதி ப்ருவாணம் நிருபதிம் காயகா முனிச்சோதிதாः तुष्टुवुस्तुष्टमनसस्तद्वागमृतसेवया नालं वयं ते महिमानुवर्णने यो देववर्योऽवततार मायया वेनाङ्गजातस्य च पौरुषाणि ते वाचस्पतीनामपि बभ्रमुद्यः अताप्युदारश्रवसः पृत्तोर्हरेः कलावतारस्य कथामृतादृताः यतोपदेशं मुनिभिः प्रचोदिताः श्लाघ्यानि कर्माणि वयं वितन्महे एष धर्मभृतां श्रेष्ठो लोकं धर्मेऽनुवर्तयन् गोप्ता च धर्मसेतूनां शास्ता तत्परिपन्थिनाम् एष वै लोकपालानां बिभत्येकस्तनौतनूः काले काले यथा भागं लोकयोरुभयोर्हितं वसुकालमुपादत्ते काले चायं विमुञ्चति समः सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः तितिक्षक्त्यक्रमं वैन्य उपर्याक्रमतामपि भूतानां करुणः शश्वधार्तानां श्रुतिवृत्तिमान् देवे वर्षत्यसौ देवो नरदेववपुर्हरिः कृच्छ्रप्राणाः प्रजाह्येष रक्षिष्यति अञ्जसेन्द्रवत् आप्यायति असौ लोकं वदनामृतमूर्तिना सानुरागावलोकेन विशदस्मितचारुणा अव्यक्तवत्मैष निगूढकार्यो गम्भीरवेधा उपगुप्तवित्तः अनन्तमाहात्म्यगुणैकधामा पृथुः प्रचेता इव संवृतात्मा दुरासदो दुर्विशः आसन्नोऽपि विदूरवत् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः अन्तर्बहिश्च भूतानां पश्यन् कर्माणि चारणैः उदासीन इवाध्यक्षो वायुरात्मेव देहिनां नादण्ड्यं दण्डयत्येष सुतमात्मद्विषामपि दण्डयत्यात्मजमपि दण्ड्यं धर्मपथे स्थितः अस्या प्रतिहतं चक्रं पृतो रामानसाचलात् वर्तते भगवानर्को यावत्तपति गोगणैः रञ्जयिष्यति यल्लोकं मयमात्मविशेष्टितैः अतामुमाहुराजानं मनोरञ्जनकैः प्रजाः दृढव्रतः सत्यसन्धो ब्रह्मण्यो वृद्धसेवकः शरण्यः सर्वभूतानां मानदो दीनवत्सलः मातृभक्तिः परस्त्रीषु पत्न्यामर्धैवात्मनः प्रजासु पितृवत्स्निग्धः किङ्करो ब्रह्मवादिनां देहिनाम् आत्मवत्प्रेष्ठः सुहृदां नन्दिवर्धनः मुक्तसङ्गप्रसङ्गोऽयं दण्डपाणिरसाधुषु अयं तु साक्षात् भगवांस्त्रयधीशः कूटस्थ आत्मा कलयावतीर्णः यस्मिन्न विद्यारचितं निरर्थकं पश्यन्ति नानात्वमपि प्रतीतं
अयं भुवो मण्डलमोदयाद्रेर्गोप्तैकवीरो नरदेवनाथः आस्थाय जैत्रं रतमातचापः पर्यस्यते दक्षिणतो यथार्कः अस्मै नृपालाः किल तत्र तत्र बलिं हरिष्यन्ति स लोकपालाः मंस्यन्त येषां स्त्रिय आदिराजं चक्रायुधं तद्यश उद्धरन्त्यः अयं महीं गां दुदुहेधिराजः प्रजापतिर्वृत्तिकरः प्रजानां यो लीलयाध्रीन् स्वशरासकोट्या भिन्दन् समां गाम करोद्यथेन्द्रः विस्फूर्जयन्नाजगवं धनुस्वयं यदाचरत्क्ष्मामविषह्यमाजौ तदा निलिल्युर्दिशि दिश्यसन्धो लाङ्गूलमुद्यम्य यथा मृगेन्द्रः एषोऽश्वमेधांशदमाजहार सरस्वती प्रादुर्भावि यत्र अहारशीद्यस्य हयं पुरन्दरः शतक्रतुश्चरमे वर्तमाने येष स्वसत्मोपवने समेत्य सनत्कुमारं भगवन्तमेकम् आराध्य भक्त्या लभतामलं तज्ज्ञानं यतो ब्रह्म परं विदन्ति तत्र तत्र गिरस्तास्ता इति विश्रुतविक्रमः श्रोष्यति आत्माश्रिता गाथाः पृथुः पृथुः पराक्रमः दिशो विजित्या प्रतिरुद्धचक्रः स्वतेजसोत्पाटितलोकशल्यः सुरासुरेन्द्रैरुपगीयमानमहानुभावो भवितापतिर्भुवः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे षोडशोऽध्यायः गोपिका जीवनस्मरणं गोविन्द गोविन्द। ॐ श्रीकृष्णार्पणमस्तु। हरिः ॐ श्रीगुरुभ्यो नमः।